षोडश सप्तदशाष्टादशोत्तर द्विसहस्रतमवर्षाणां कृते दिल्ल्यां राष्ट्रपतिसम्मानप्रमाणपत्राणि प्रदत्तानि। पुरस्कारवितरणसमारोहे मुख्यातिथित्वेन उपराष्ट्रपतिना एम् वेंकैया नायडुना अन्याः भाषाः समेत्य संस्कृतभाषायाः विद्वद्भ्यः पुरस्काराः प्रदत्ताः। अवसरेऽस्मिन् संस्कृतस्य युवविद्वांसोऽपि महर्षिबादरायणव्याससम्मानेन सभाजिताः। मुंबय्यां द्वाविंशतिवर्षीय जैनमुनये श्रीराजविजयसुन्दरवर्याय संस्कृतकाव्यकृतये अष्टादशाधिकद्विसहस्रतमवर्षीयः युवसाहित्याकादमी पुरस्कारः। साहित्याकादम्या षष्टिवर्षेतिहासे तावत् प्रथमतया संस्कृतक्षेत्रे विरक्तश्रमणसाधकाय पुरस्कारोऽयं प्रदत्तः। कालिदाससंस्कृतजीवनवृत्तिसम्मानेन संस्कृतविद्वद्वरेण्याः वसन्तगाडगिल्, लीनारस्तोगी, वसन्तकुमारभट्टाः नागपुरस्य रामटेकस्थेन कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयेन सम्मानिताः।